श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवम् यतीन्द्रप्रभलं वन्दे रम्यजामातरं मुनिम् लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् यो नित्यमच्युतपदाम्बुजयुग्मयुग्मा व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्मि निजैकसिन्धो रामानुजस्य चरणौ शरणं प्रपद्ये मातापिता युवतयस्तनया विभूतिः सर्वैर्देव नियमेन मदन्वयानाम् आद्यस्मयात्मनोभिरामम् श्रीमद्गुरुगणप्रणमामि श्री भक्तिसारकुलशेखर योगिवाह भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रा श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् ॐ भगवन्नारायणाभिमतानुरूपस्वरूपरूपा गुणविधमैश्वर्यशीलाद्यनवधिकातिशया असङ्ख्येयकल्याणगुणगणा पद्मवनालया भगवती श्रियन्ते नित्यानपायिनी निरवध्या देवदेव दिव्यमहिषी अखिलजगन्मातरम् अस्मन्मातरम् अशरण्यशरण्याम् अन्यशरणः शरणमहं प्रपद्ये वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरस्वतीये सरोजास्ते भगवदनां शुभगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूमिहरिप्रसीद मह्यम् प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां सुखिं स्वाहां सुधां सुधां धन्यां निरण्मयीं लक्ष्मीं दीर्घपुष्टां निधारयीं महितिं जलितिं कीर्तां वसुधां वसुधारिणीं नमामि कमलां नाम्नां क्षुरां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिं परमां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मजयां करुणां लोकमातरम् भक्तप्रियां भक्तहस्तां भक्ताक्षीं भक्तसुन्दरीं भक्तवत्सलां भक्तमुखीं भक्तनाभप्रियां नमामि पद्ममालाधरां देवीं भक्तिनीं भक्तनन्दिनीं पुण्यगन्धां सुप्रसन्नां
श्रीमन्मङ्गलाचलद्धविभवद्वृणेन्द्रगङ्गाधराम् त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मातर्नमामि कमले कमलायताक्षी श्रीविष्णुरुद्रकमलवासिनि विश्वमातः क्षीरोमये कमलकोमलगर्भगौरी लक्ष्मीप्रसीद सततन्नमतां शरण्ये शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य विरलवक्त्राद्याः पारिषद्याः परश्यतं विघ्नन्ति सततं विश्वक्सेनन्दमाश्रये व्यासं वसिष्ठनर्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे सुततानन्दबोधयिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः हरिकारागशुद्धाय नित्याय परमात्मने सदैवरूपरूपाय विष्णवे सर्वविष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनाय च सर्वशः युधिष्ठिरश्चात्तनवं पुनरेवाप्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वार्येकं परायणम् स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते दुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषस्तततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यं श्रेयमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मण्यं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मनः यद्भक्त्या पुण्डरीकाक्षं स्तवैरच्चेतरः सदा परमय्यो महत्तेजः परमय्यो महत्तमः परमय्यो महद्ब्रह्म परमय्यः परायणम् पवित्राणां पवित्रयो मङ्गलानां च मङ्गलम् देवतानां च भूतानां योगिरभिराम यः सर्वाणि भूतानि भवत्यादिवादने यस्मिन् प्रलयस्यास्ति पुनरेव विजयते यस्य लोकप्रधानस्य जगन्नाथस्य भूमते विष्णोर्नाम सहस्रं मे शृणुतापभयावहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये विष्णोर्नाम सहस्रस्य वेदव्यासो महान् ऋषिः छन्दो विष्णुस्तथा देवो भगवान् देवकीसुतः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं ब्रह्मविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भागवती
सृष्टेति शक्तिः उद्भवाक्षोभनो देवैः परमो मन्त्रः सिद्धभिन्नन्दकी चक्रीति कीलकम् शार्ङ्गधन्वागदाधरैत्यस्त्रम् प्रधान्मवाणि रक्षोऽभ्यैति नेत्रम् त्रिधामासामगस्सामेति कवचम् आनन्दवरब्रह्मेति योनिः ऋतुसुदर्शनकालेति दिग्बन्धः श्रीविश्वरूपैति ध्यानम् श्रीमहाविष्णुकैङ्कर्यरूपे सहस्रनामजपे विनियोगः क्षीरोदन्मत्प्रदेशे शुचिमनिविलसत्सैकते मुक्तिकानाम् मालाक्लुप्ता सनस्तस्फटिकमणिभैर्मुक्तिकैर्मण्डिताः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयार्डलिनगदा सिंहपालर्मुकुन्दः भूः पादो यस्य नाभिर्निलदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्योर्मुखाभिलानो यस्य वास्तेयमब्धिः अन्तस्थै यस्य विश्वं सुरनरगर्गो भोगिगन्धर्वदैत्यैः चित्रं रं यदे तं त्रिभुवनमभूषणं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिरुध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं नीलकौशेयवासं श्रीवत्सान्तं कौस्तुभोद्भासिताङ्गं पुण्योमेकं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुवेक्षणं सहावक्षस्थलशोभितोस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् हरिः ओम् विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतभूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव लोको योगविदां नेता प्रधानपुरुषेश्वरः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानर्भूतादरनिधिरव्ययः प्रभुरीश्वरः स्वयम्भू शम्भुरादित्यः पुष्कराक्षो महास्वनः परमेयो हृषीकेशः पद्मनाभो वरप्रभुः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रकर्दनः ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः सुरेशशरणं शर्म विश्वरेताः प्रजाभवः सर्वेश्वर सिद्धः सिद्धिः सर्वादिरक्षितः सर्वसुमनः सत्यः समात्मा संवितः समः रुद्रो बहुशिरा बभ्रन्विश्वजोनिस्तुतिश्रवाः सर्वविद्वानर्विश्वक्सेनो जनार्दनः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः